अभिवादये अहमस्मि गविशत द्विवेदी अत्र भवतां भवतीनां च स्वागतं दूरदर्शन वार्ता प्रसारणेस्मिन् अथ वार्ताः। मध्यप्रदेशे हरदास्थले भीषण रेल दुर्घटना दुरापन्ना, रेलयानद्वयं रेलपट्टिकातः अवतीर्णम्। हरदास्थलात् प्रायः 25 किलोमीटर दूरे मुंबईतः बनारसं प्रति गच्छत् कामायनी एक्सप्रेस इति द्रुतगामी रेलयानं मार्गात् अवतीर्णम्। अपरतः जबलपुरतः मुंबईं प्रति गच्छत् जनता एक्सप्रेस रेलयानमपि तस्मिन्नेव स्थले मार्गात् अवतीर्णम्। दुर्घटना कारणात् कामायनी एक्सप्रेस इति रेलयानस्य 4 कक्षाः अथ च जनता एक्सप्रेस रेलयानस्य 5 कक्षाः माचक नदी तटे निपतिता। अस्यां दुर्घटनायां 15 जनानां मृत्युः पुष्टीकृता अस्ति। साहाय्योद्धारवृन्दं चिकित्सकीयवृन्दञ्च घटनास्थलं प्रति प्रेषिते स्तः। मध्यप्रदेशे रेलदुर्घटना सम्बद्धाः सूचनाः अधिगन्तुं दूरभाषाङ्कद्वयं प्रसारितमस्ति। हरदास्थलस्य दूरभाषसङ्केतोऽस्ति 0975246000088। बीनास्थलस्य दूरभाषसङ्केतः वर्तते 0758022205। पाकिस्तानस्य अन्वीक्षणाभिकरण पूर्व प्रमुखः तारिक खोसा न्यगादीत् यत् 2008 वर्षे मुंबई आतंक्याक्रमणस्य षडयंत्रं पाकिस्ताने एव रचितमासीत्, अथ च तत एव आक्रमणमिदं सम्पादितम्। एतदर्थं लश्करे तैयबा संघटनस्य आतंकवादिनां कृते सिंध क्षेत्रे प्रशिक्षणं प्रदत्तमासीत्। प्रस्तूयन्ते तावत् द्रुतवार्ताः। लोकसभाध्यक्षया 25 कांग्रेस दलीय सांसदानां निलम्बनमभिलक्ष्य संसदः सदनद्वये गतदिने अपि गतिरोधः प्रावर्तत। विपक्षस्य कोलाहलकारणात् राज्यसभा दिवसावधये स्थगिता, अपरतः लोकसभायां समाजवादी पार्टी राष्ट्रिय जनता दल वामदलै सदनस्य बहिष्कारः कृतः। भूम्यधिग्रहण विधेयक विषये संसदीय समितेः अनुशंसां स्वीकर्तुं प्रशासनेन संकेतितम्। अनया समित्या अस्य मासस्य 7 दिनाङ्के स्वीय विवरणं प्रस्तोष्यति। नैराश्यजनिकां विकासरोधि नीतीनां च कृते कांग्रेस दलं विरुध्य भाजपा संसदीय दलेन प्रस्तावः अभ्युपगतः। संसदः वर्षाकालिक सत्र सम्बद्धान् विषयान् अभिलक्ष्य परिचर्चार्थं भाजपा संसदीय दलस्य उपवेशनं गतदिने समाकारितम्। पवनहंस समवायस्य उदग्रयानमेकं गतदिने डिब्रुगढात् अरुणाचल प्रदेशं प्रति उड्डयनानन्तरं विलुप्तं जातम्। उदग्रयानस्य अन्वेषणाभियानं प्रारब्धमस्ति। पाकिस्तानीय कारागृहात् विमुक्ताः 63% भारतीय धीवराः गतदिने बाघा सीममार्गेण स्वदेशं प्रतिनिवृत्ताः। 10 मासपूर्वम् एते पाकिस्तानीय जलसीम्नि मत्स्याहरणकाले निगृहीताः आसन्। अन्ताराष्ट्रिय सीम्नि पाकिस्तानीयैः सैनिकैः पुनरेकदा संघर्षविरामोल्लङ्घनं विहितम्। पाकिस्तानपक्षतः गोलिकावर्षणेन एकः युवकः मृतः, भारतीयभटैरपि समुचितं प्रत्युत्तरितम्। अतिवृष्टया जलौघकारणाच्च पश्चिम बंगाले स्थितिः गभीरा वर्तते। पश्चिम बंगाल गुजरात राजस्थानेषु जलौघकारणात् अधुनावधि 78% जनाः मृताः। रेलमन्त्री सुरेश प्रभु जीवाश्म ईंधन प्रयोग विषये चिन्तां प्रकटयन् सौरोर्जसः प्रयोगस्य आवश्यकता सबलं प्रत्यपादयत्। श्रीप्रभु प्रावोचत् यत् कार्बनोत्सर्जनेन जलवायु परिवर्तनं भवति। रिजर्व बैंकेन स्वीया मौद्रिक नीतिः घोषिता, कुसीद मितिषु किमपि परिवर्तनं नैव विहितमस्ति। लीबिया देशे बन्दीकृतः सिर्त विश्वविद्यालयस्य भारतीय शिक्षकः लक्ष्मीकान्तः स्वदेशं प्रतिनिवृत्तः। स्वीय सुरक्षित स्वदेश प्रत्यावर्तनार्थं तेन भारत प्रशासनं प्रति कृतज्ञता प्रकटिता। गतदिने प्रशासनेन अवैधधन विषये दीर्घा परिचर्चा आयोजिता। अस्याः चोद्देश्यं जनानाम् अवैधधनविषये शङ्कानिवारणम्। प्रशासनेन आश्वासितं यत् नूतन अवैधधनविधौ अघोषितसम्पत्तेः सूचना प्रदातॄणां करदातॄणां हितविषये अवधानं प्रदास्यते। राजस्वसचिवेन उक्तं यत् विधिरियम् अतीव पारदर्शी निष्पक्षः च वर्तते।
वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्।